श्री दुर्गा सूक्तम् जातवेदसे सुनवाम सोमपराधिपदो निदः आतिवेदः सन वर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितायग्निः त्वामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुररसितरसे नमः अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति प्रतिदुर्गाणि विश्वा बुश्च पृथ्वी बहुवा न उर्वी भवादो गाय धनयाय संयो विश्वानि नो दुर्गः जातवेद सिन्धुं ननावा दुरिदादिपश्यि अग्ने अग्निवन्मनसा गृह्णे अस्माकं बोध्यवितादधूनुं पृतनार्जित सहमान मुग्रमग्नि सुवेम परमात्स नस्तात् तना पश्यदति दुर्गाणि विश्वाक्षामद्वेवो अतिदुरिदाज्ञग्निः प्रक्ष्णोक्षिगमीत्यो अध्वरेषु तनाच्च होतानव्यस्य ददत्सि स्वाञ्चाग्नेदनुवं बिभ्रयस्वास्यमभ्यं च सौभगाय जस्व ये गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसंस्तरेम नागस्य पुष्टमभिसंववसानो वैष्णवीं लोकैकमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।